श्रीगुरुभ्यो नमः। भूषणसारः स्फोटनिर्णयः सिद्धान्तनिष्कर्षम् आह। सिद्धान्तः वाक्यस्फोटः अतिनिष्कर्षे तिष्ठति इति मतस्थितिः। साधुशब्दे अन्तर्गता हि बोधकाः न तु तत्स्मृताः। सामान्यतया वदामि, अतिनिष्कर्षे अत्यन्तं निष्कर्षः अतिनिष्कर्षः इत्युक्ते परमसिद्धान्तः कः इति पृष्टे वाक्यस्फोटः अतिनिष्कर्षे तिष्ठति इति मतस्थितिः। वैयाकरणानां मतस्थितिः एवमस्ति। साधुशब्दे अंतर्गता हि बोधकाः न तु तत्स्मृताः। इदानीं बोधकत्वं प्रसङ्गात् अयं विषयः आगतः। बोधकः अर्थबोधकः कः इति एकः विचारः आगच्छति। अस्माकं व्यवहारे साधुशब्दः अपि अस्ति, असाधुशब्दः अपि अस्ति। गौः इति तावत् साधुशब्दः, गावी इति तावत् असाधुशब्दः। अर्थबोधजनकः साधुशब्दः एव वा अथवा असाधुशब्दः एव वा अथवा असाधुशब्दोपि अर्थबोधकः वा इति संशयः। तत्र विचारे एवं वदन्ति, केचन एवं वदन्ति, साधुशब्दः एव बोधकः, असाधुशब्दः बोधकः नास्ति इति केषांचित् मीमांसकानाम् अभिप्रायः। केषांचित् इत्युक्ते मीमांसकानां। ते किं वदन्ति, गौः इति साधुः शब्दः, अस्मादेव शब्दात् अयमेव शब्दः सास्नालाङ्गूलादिमत् पदार्थबोधजनकः, अयमेव साधुः। गावी इत्युक्ते सः शब्दः साधुशब्दबोधं न जनयति इति तेषां सिद्धान्तः। तर्हि कश्चन पामरः विद्यते। एकः प्रथमः तत्र किं प्रयोजकपामरः, कश्चन प्रयोज्यपामरः। प्रयोजकपामरः गावी इति वदति। तच्छ्रुत्वा प्रयोज्यपामरः गाम् एव अयं निर्दिशति इति ज्ञात्वा कार्ये प्रवर्तते। तर्हि असाधुशब्दः प्रयुक्तः, असाधुशब्दात् तस्य ज्ञानं कथं जातम् इति प्रश्नः। तस्मिन् विषये ते किं वदन्ति, गावी इति शब्दस्य गोपदार्थबोधने सामर्थ्यं यद्यपि नास्ति, तथापि गौः इति शब्दस्मृतिद्वारा तदर्थं बोधयति इति ते वदन्ति। सः महान् विचारः, तत् त्यजामि। अत्र साधुशब्दे अन्तर्गताः हि बोधकाः न तु तत्स्मृताः तेन स्मृताः शब्दाः बोधकाः इति न इति वदन्ति। अस्य विवरणं तावत् उत्तरे आगच्छति। भवतु। न अनन्तरं पश्यामः। किमस्ति? वाचकाः न तु तैः स्मृताः, साधुशब्दैः न स्मृताः एते अर्थाः। असाधुशब्दवाचकः किं भवतु, अधः पश्यामः। इदानीं पाठभेदः अस्ति। तर्हि पदपरिवर्तनं बोधकः इति तत्र वाचकः अस्ति। तत्स्मृताः इति अस्ति, तैः स्मृताः इति भवतु। इदानीम् अस्याः कारिकायाः अर्थः। यद्यपि वर्णस्फोटः, पदस्फोटः, वाक्यस्फोटः, अखण्डपदवाक्यस्फोटः इत्युक्ते अखण्डपदस्फोटः
अखण्डवाक्यस्फोटः वर्णपदवाक्यभेदेन त्रयः जातिस्फोटाः इत्युक्ते वर्णजातिस्फोटः, पदजातिस्फोटः, वाक्यजातिस्फोटः इति अष्टौ पक्षाः सिद्धान्तसिद्धाः वा एवञ्च अष्टौ स्फोटाः सिद्धान्तसिद्धाः। तर्हि वाक्यग्रहणम् अनर्थकं। श्लोके वाक्यस्फोटः इति अस्ति किल, वाक्यस्फोटः अतिनिष्कर्षेण अष्टौ स्फोटाः अतिनिष्कर्षे तिष्ठन्ति इति मतस्थितिः इति वक्तव्यम्। अष्टौ स्फोटाः अपि किल सिद्धान्ते निर्णीताः। तर्हि वाक्यस्फोटः इति किमर्थम् एकः स्फोटः निर्दिश्यते इति पृच्छति। अवगतं वा? अतः वाक्यग्रहणम् अनर्थकं। श्लोके वाक्य इति शब्दग्रहणम् अनर्थकं, दुरर्थकं च, न केवलम् अनर्थकं, दुरर्थकम्। एकस्मिन् तावत् अष्टौ मुख्याः इति एकत्र, अन्यत्र तावत् एक एव मुख्यः इति। तर्हि दुरर्थः किल, अपार्थः भवति किल, दुष्टः अर्थः भवति। तथापि अतिरिक्तानाम् अन्येषाम् अपि अवास्तवत्वबोधनाय तदुपादानम्। किमर्थं वाक्यस्फोटोति निष्कर्षे इति वाक्यशब्दः तत्र प्रयुक्तः इति पृष्टे, यद्यपि इतरे स्फोटाः सन्ति तथापि वाक्यस्फोटः एव अत्यन्तं वास्तवः इति बोधनाय तथा उक्तं। तथापि वाक्यस्फोट अतिरिक्तानाम् इतरेषां सप्तानाम् अन्येषाम् अपि अवास्तवत्वबोधनाय। तर्हि यद्यपि वर्णाः तावत् बोधकाः न, पदानि न बोधकानि इति प्रथमस्तरे उक्तं। तर्हि वर्णस्फोटः बोधकः, पदस्फोटः बोधकः, वाक्यस्फोटः बोधकः इति सामान्यतया उक्तं। तदपि सत्यं न, तेषाम् अष्टानां मध्ये वाक्यस्फोटः एव इत्युक्ते एतत् सर्वम् असत्यम् इति बोधनाय तत्पदं तत्र प्रयुक्तम्। सत्यं। तथापि वाक्यस्फोटातिरिक्तानाम् अन्येषामपि न केवलं पदम् अवास्तवम्, अपि तु पदस्फोटः अपि अवास्तवः। एवं सर्वं बोधनाय तदुपादानम्। एतदेव ध्वनयति अतिनिष्कर्षे इति मतस्थितिः वैयाकरणानां। केषां मतस्थितिः? वैयाकरणानां मतस्थितिः। के ते वैयाकरणाः इति पृष्टे महाभाष्यकारादयः तेषां। तत्र क्रमेण सर्वान् तान् निरूपयन् वर्णस्फोटं प्रथममाह साधुशब्द इति। साधुशब्दान्तर्गताः वाचकाः न वा इति विप्रतिपत्तिः। इदानीं भवतु, इदानीं साधुशब्देऽन्तर्गता हि बोधका न तु तत्स्मृताः इति विद्यते किल। इदानीं सः विचारः किमर्थः इत्युक्ते वर्णस्फोटविषये। मया तावत् गौः गावी इति उक्तं किल, तदपि मास्तु, वर्णस्फोटविषये सः विचारः। तत्र क्रमेण तान् सर्वान् निरूपयन् वर्णस्फोटं प्रथममाह साधुशब्द इति। साधुशब्दान्तर्गताः वाचकाः न वा इति विप्रति। तर्हि वाचकशब्दः एव तत्र साधुः स्यात्। साधुशब्देऽन्तर्गता हि वाचका न तु तत्स्मृताः। अत्र व्याख्याने वाचकाः इति शब्दः अस्ति किल, अतः तत्रापि वाचकाः इति, न तु बोधकाः। साधुशब्देऽन्तर्गता हि वाचका न तु तत्स्मृताः। तत्र बोधकाः इति अस्ति, वाचकाः इति। एवं च का विप्रतिपत्तिः? विप्रतिपत्तिः इत्युक्ते यत्र विषयः एकः एव, तस्मिन् विषये एकस्मिन्नेव विषये यदि विरुद्ध अभिप्रायद्वयं विद्यते तर्हि सः विषयः विप्रतिपन्नः इति उच्यते। एकः एव विषयः, तत्र केचन एवं वदन्ति, तद्विरुद्धतया अन्ये अन्यथा वदन्ति। तर्हि तादृश तत्र कोटिद्वय विषयः यः विद्यते सः विप्रतिपन्नः। तस्य कोटिद्वयस्य विप्रतिपत्तिः इति नाम। विमतं तदेव विमतम्। इदानीं तावत् साधुशब्दः एकः अस्ति। कः? गौः इत्येव स्वीक्रियताम्।
गौः इति शब्दे ग औ ह विसर्गः इति त्रयः सन्ति। साधुशब्दे अन्तर्गताः एते वाचकाः न तु तत् स्मृताः। तत्र एते एव वाचकाः इति केचन, एतेन वाचकाः एतैः स्मृताः ये सन्ति ते एव वाचकाः इति पक्षद्वयं। साधुशब्द इति साधुशब्दान्तर्गताः वाचकाः न वा, वाचकाः इति एकः पक्षः, न वाचकाः इति अन्यः पक्षः। एवं विप्रतिपत्तिः, विरुद्धा प्रतिपत्तिः, प्रतिपत्तिः नाम ज्ञानं, निश्चयज्ञानं, तद् निश्चयज्ञानद्वयमपि विरुद्धं विद्यते। ये केचन एवं वदन्ति सत्यम् एवमेव इति, केचन वदन्ति अन्ये सत्यम् एवमेव इति वदन्ति। विधिकोटिः अन्येषां नेति वैयाकरणानाम्। इदानीं मया किमुक्तं, प्रथमं गौः गावी इति उदाहरणं तन्न, तत्र गौः इति शब्दे ग औः इति त्रयः सन्ति, ते एव वाचकाः इति अन्येषां, सर्वेपि शास्त्रकाराः एवमेव वदन्ति। साधुशब्दे ये वर्णाः सन्ति अवयवाः ते एव वाचकाः, ते एव बोधकाः, तेभ्यः एव अर्थज्ञानं भवति इति। न इति वैयाकरणानां, वैयाकरणाः वदन्ति न, गौः इत्यत्र ग औः इति एते न वाचकाः इति वैयाकरणाः। साधुशब्दे पचति रामः इत्यादि प्रयुज्यमाने अन्तर्गताः तिव्विसर्गादयः एव बोधकाः। पुनः अपि तद्विवृणोति तद्वाक्यं, साधुशब्देऽन्तर्गता हि इति विद्यते किल। साधुशब्दः नाम कः, पचति इत्येवं तिङन्ताः साधुशब्दाः, रामः इत्येवं सुबन्ताः साधुशब्दाः इत्यादि प्रयुज्यमाने अन्तर्गताः तिब् विसर्गादयः, पचति इत्यत्र तिप्, रामः इत्यत्र विसर्गः, एते एव बोधकाः, बोधकाः नाम वाचकाः। सत्यं, सत्यं, वाचकाः इत्युक्तम्। एवञ्च पक्षद्वयमस्तु, वाचकाः। तस्यैव शक्तत्वस्य प्राग्व्यवस्थापितत्वात्, तत्र ते कारणं वदन्ति। रामः इत्यत्र विसर्गः एव वाचकः, पचति इत्यत्र ती एव वाचकः इत्यत्र किं प्रमाणं, केचन वदन्ति किल। तेषां पक्षे किं प्रमाणम् इत्युक्ते, त्वया एव व्याकरणशास्त्रे ती इत्यस्य कर्तार्थः, ती इत्यस्य भावनार्थः, विसर्गस्य तावत् प्रातिपदिकार्थः एव अर्थः, त्वया एव उक्तं, त्वया एव व्यवस्था कृता, अतः व्यवस्था व्याकरणशास्त्रे एव विद्यते किल, अतः तेषामेव वाचकत्वं। तस्यैव शक्तत्वस्य, तस्यैव इत्युक्ते तिपि प्रत्ययस्य सुब् प्रत्ययस्य इति, तस्यैव शक्तत्वं, शक्तिः विद्यते इति प्राग्व्यवस्थापितत्वात्, प्राग्व्यवस्था कृता, न तु तैः स्मृताः। इदानीं तावत् मया किम् उक्तं, गौः इति गावी इति शब्देन गौः इति शब्दः स्मर्यते, सः न विषयः, तद्यज्यताम्, अन्यथा मया उक्तं तन्न, अत्र अन्यः विषयः। इदानीं पश्यतु, व्याकरणे तत्र पचति इति वदामः, पचु धातुः ति इति, लोकः सामान्यलोकः पचति इत्युक्ते पचति इति शब्दमेव जानाति, प्रकृतिप्रत्ययमपि न जानाति, किमपि न पचति इति शब्दसमूहमेव, निर्विकल्पकं ज्ञानमेव तस्य पचति इत्येवं, तत्र प्रकृतिप्रत्ययरूपविशेषणप्रकारज्ञानं विना एव केवलं पचति इति ध्वनिसमुदायस्य ज्ञानं भवति। परन्तु वैयाकरणः किं जानाति, ति इति विद्यते किल, ति इति अयं तावत् आदेशः, पूर्वं लट् एव आसीत्, लट् लकारस्य स्थाने तिप् प्रत्ययः आगतः, रामः इति विसर्गः श्रूयते, विसर्गात् पूर्वं तत्र सु इति प्रत्ययः आसीत्। एवञ्च वैयाकरणाः किं चिन्तयेयुः, व्याकरणशास्त्रे सु इति स्थानी विद्यते, तस्य एव अर्थः कल्पितः, तिप् इति स्थानी विद्यते, तस्य एव अर्थः विद्यते, लट् तस्य एव अर्थः विद्यते। तर्हि ते किं चिन्तयन्ति, पचति इत्युक्ते ति इति केवलम् आदेशः, तस्य स्थानी तावत् लट् एव विद्यते, एवञ्च तत्र भावना अर्थः कस्य इत्युक्ते लट् विद्यते किल, तस्य एव अर्थः,
इतरशास्त्रकाराः अन्ये इति उक्तं किल। एवञ्च पचति इत्यनेन ये स्मृताः, के स्मृताः? ति इत्यस्य स्थाने विद्यते लट्, विसर्गस्य स्थाने विद्यते सुप् सु इत्येवं एतैः श्रूयमानैः ति इत्येतत् श्रुत्वा लट् लकारं स्मरन्ति, विसर्गं श्रुत्वा सु इति प्रत्ययं स्मरन्ति। स्मृतात् तस्मादेव ति इति प्रत्ययात् अर्थबोधः, स्मृतात् सु इत्यस्मादेव अर्थबोधः इति ते वदन्ति। तैः स्मृताः लादयः स्वादयश्च इति ते वदन्ति, न इति वदन्ति वैयाकरणाः। वैयाकरणाः एव एतादृशकल्पनां कृतवन्तः। कल्पनां कृत्वा एतत् सर्वं नास्ति इति ते एव वदन्ति। कल्पना किमर्था इत्युक्ते लाघवार्थं तावदेव। तव शास्त्रेपि लाघवार्थं। मीमांसायामपि ते किं वदन्ति, तत्र लकारम् आश्रित्य भावनाविषये वदन्ति किल। तत्र लत्वं लिट्वं पुनः लिटि एव इति वदन्ति किल। तदर्थमपि किञ्च तृतीया श्रुतिः अङ्गत्वं बोध्यते इति वदन्ति। तत्सर्वं तव लाघवार्थमेव इयं कल्पना कृता इति वदन्ति। ये तु प्रयोगान्तर्गताः तिब्विसर्गादयः न वाचकाः। प्रयोगान्तर्गताः तिब्विसर्गादयः, पचति इति प्रयोगे ति अन्तर्गतः, तिब् विसर्गादयः इति विद्यते किल। तिब् इत्यपि ति विसर्गादयः इति वक्तव्यं, यतः लोकः ति इत्येव जानाति, तिप् इति न जानाति। अतः प्रयोगान्तर्गताः ये तिब् विसर्गादयः न वाचकाः, ते वाचकाः न। तेषां बहुत्वेन शक्त्यानन्त्यापत्तेः। कारणं किम् इति वदति, पश्यतु। तत्र यदि श्रूयमाणानां वाचकत्वं, श्रूयमाणाः एव यदि अर्थबोधकाः, तर्हि बहवः श्रूयन्ते। बहूनाम् अर्थः मया वक्तव्यः। कुत्र? रामः इत्यत्रापि विसर्गः श्रूयते, हरिः इत्यत्रापि विसर्गः श्रूयते, गुरुः इत्यत्रापि विसर्गः श्रूयते। तर्हि रामः इत्यत्र अन्ते विद्यमानस्य विसर्गस्य बोधकत्वं, हरिः इत्यत्र अन्ते विद्यमानस्य इति पृथक् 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 विसर्गस्य बोधकत्वं कल्पनीयं। यदि तावत् एते विसर्गाणां शक्तिः नास्ति, प्रातिपदिकार्थरूप अर्थं बोधयितुं विसर्गाणां शक्तिः नास्ति। एते सर्वेपि विसर्गाः कस्य स्थाने आगताः? सु इत्यस्य स्थाने। एवञ्च तस्यैव वाचकत्वं सु इति एकः एव। एकस्य सु इत्यस्य स्थाने हरिः इत्यत्र विसर्गः आगतः, तस्यैव सु इत्यस्य स्थाने रामः इत्यत्र विसर्गः, गुरुः। तर्हि मूलभूतः एकः इति कृत्वा तत्र एव यदि शक्तिः इति कल्प्यते, तर्हि सर्वत्र लाघवं भवति। इदल्ल न कोडिङ्ग् यूस् आगु। प्रयोगे ये सन्ति ते तावत् बहवः सन्ति। अतः एतेषु शक्तिः मास्तु, एतेषां समेषां मूलभूतत्वेन एकः कल्प्यतां। तत्र एव सर्वविधा शक्तिः अस्ति इति यदि निश्चिनुमः, सत्यं, तर्हि ते सर्वेपि अर्थाः आदेशेषु आगच्छन्ति इति लाघवं तद्वदति। இதெல்லாம் தான் உங்களுக்கு என்ன கோடிங்க்கு சௌரியம் சொல்லுவான். இது மாதிரி அவள் யோசிச்சிருக்காளே, ஆனந்தியம் லாഘவம் யோசிச்சிருக்காளா இல்லையாவா? ஏது பிரயோகாந்தர்கதாக திவ்விசர்காதயः न वाचकाः तेषां बहुत्वेन विसर्गाः बहवः सन्ति। शक्ति आनन्त्यापत्तेः, शक्त्यानन्त्यं पृथक् पृथक्। रामः इत्यत्र विसर्गे शक्तिः, गुरुः इत्यत्र विसर्गे शक्तिः, शिवः इत्यत्र विसर्गे शक्तिः, पृथक् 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 कल्पनीयं। शक्त्यानन्त्यापत्ति। एधाञ्चक्रे ब्रह्म इत्यादौ आदेशु लुगादेः अभावरूपस्य बोधकत्व असम्भवाच्च अन्यः अपि क्लेशः भवति। कः क्लेशः? पश्यतु, यदि ति इत्यस्य एव शक्तिः विद्यते, तर्हि कुत्रचित् ति इत्यस्य लोपः भवति। एधाञ्चक्रे इति तत्र ति एव नास्ति। यदि ति विद्यते तदानीं ति इत्यस्य एव बोधकत्वम् इति कल्प्यते। यत्र ति नास्ति तत्र अर्थबोधः न स्यात्, परन्तु तत्रापि अर्थबोधः अपेक्ष्यते। मम पक्षे तावत् ति इत्यस्य शक्तिः नास्ति,
तस्य मूलभूतः कश्चन विद्यते किल लट् तस्यैव शक्तिः इत्युक्ते लटः स्थाने यः ति सः कदाचित् श्रूयते कदाचित् न श्रूयते क्लेशः नास्ति तर्हि किमपि एकम् उपायं वयं वदामः तव पक्षे तावत् प्रधानभूतः यदि नश्यति तर्हि सर्वं नश्यति मम तावत् अयं प्रधानः न प्रधानः अन्यः यथा वा युद्धे राजा अन्ते एव आगमिष्यति राजा प्रथमं न आगमिष्यति प्रथमं तावत् सर्वेपि सैनिकाः आगच्छेयुः प्रथमं यदि सः राजा आगच्छति यदा सः मृतः भविष्यति तर्हि सर्वमपि युद्धं समाप्तिमेष्यति अतः किं वदति यत्र तावत् आदेशः न श्रूयते तत्र अर्थबोधः न स्यात् कुत्र एधाञ्चक्रे अन्यत् किमस्ति तत्र ब्रह्म ब्रह्मणि ब्रह्माणि इति विद्यते तत्र नपुंसकलिङ्गशब्दः विसर्गः सु इति विसर्गे सत्येव कर्तृरूपः अर्थः बोध्येत विसर्गः नास्ति तर्हि कर्ता नास्ति इति स्यात् तव पक्षे मम पक्षे तावत् विसर्गस्यापि मूलभूतः सु इति विद्यते एवञ्च तस्यैव शक्तिः सः तत्र आगत्य गतः अतः तत् शक्तिः स्यात् इति अहं वक्तुं कल्पयामि यथाञ्चक्रे ब्रह्म इत्यादौ आदेशलुगादेः अभावरूपस्य तत्र किम् एकत्र तावत् आदेशः अन्यत्र तावत् लुक् आदेशः वा भवतु लुक् वा भवतु आदेशः सत्यं सत्यं तत्र किं भवति एदाञ्चक्रे इत्यत्र एत्वम् आगतं तत्र किं नलतु सुस्थलसुथ नल्वमाः परस्मैपदानाम् इति तत्र किम् आगतं नल् तस्य किम् आगतं एत्वे कृते एधाञ्चक्रे इति रूपम् आगतं परन्तु ति इति नास्ति विषयः तावत् ति इति नास्ति एवञ्च आदेश लुगादेः आदेशः वा भवतु लुक् वा भवतु सः कथं विद्यते अभावरूपः अस्ति सः कथं विद्यते अभावः विद्यते कस्य अभावः ति इत्यस्य अभावः ब्रह्म इत्यत्र सुप् इत्यस्य अभावः एव लुक् विसर्गस्य अभावः सत्यं नास्ति अभावरूपस्य बोधकत्व असम्भवात् किन्तु तैः स्मृताः लकार वयं किं वदामः एते प्रकृते कोऽपि भवतु प्रयोगे विसर्गः वा भवतु विसर्गस्य किमपि साधकत्वं नास्ति विसर्गेण कः स्मर्यते सु इति स्मर्यते तस्य बोधकत्वम् इदानीं ति विद्यते वा ति इत्यनेन कः स्मर्यते लट् स्मर्यते यथाञ्चक्रे ये विद्यते तेन कः स्मर्यते लट् स्मर्यते तस्य बोधकत्वम् इत्युक्ते क्लेशः नास्ति स्मृतानां बोधकत्वं न तु श्रुतानाम् अत्र वर्णस्फुटविषये किन्तु तैः स्मृताः लकाराः स्वादयश्च वाचकाः लत्वस्य जातिरूपतया शक्ततावच्छेदकत्व औचित्यात् तत्र लत्वं विद्यते लत्वं तावत् जातिः लत्वं कुत्र विद्यते सर्वत्र सर्वेषु अपि लकारेषु विद्यते पश्यतु लट् लिट् लुट् लृट् लेट् इति वदामः तत्र सर्वत्र किं विद्यते लत्वं विद्यते लत्वजातिः एवञ्च लत्वजातिः यत्र यत्र विद्यते तत्र सर्वत्र भावनारूपार्थबोधकत्वम् अथवा कर्तृरूपार्थबोधकत्वं सिद्ध्यति मम पक्षे तावत् कर्ता तव पक्षे तावत् भावना भवतु लत्वस्य जातिरूपतया शक्ततावच्छेदकत्वं लत्वमेव शक्ततावच्छेदकम् इत्युक्ते लिट्लकारेपि लत्वं विद्यते लुट्लकारेपि लत्वं विद्यते तत्र च शक्ततावच्छेदकावच्छिन्नाः ते सर्वेपि लकाराः औचित्यात् अव्यभिचाराच्च व्यभिचारः अपि न भवति किं कारणं तत्र लुक् वा भवतु आदेशः वा भवतु आगमः वा भवतु सर्वत्र किम् अवच्छेदकं लत्वं भवति सर्वत्र अवच्छेदकं तावत् तत्र सुप्त्वं स्यात् एवञ्च सुप्त्वावच्छिन्नः आदेशः सुप्त्वावच्छिन्नः लुक् सुप्त्वावच्छिन्नः आगमविशिष्टः सर्वोपि विद्यते इति कारणं सर्वत्र क्लेशः एव नास्ति अव्यभिचाराच्च आदेशानां भिन्नतया परस्परव्यभिचरितत्वात् तत्र आदेशाः एव वाचकाः इति यदि अङ्गीक्रियते तर्हि कः श्रमः आदेशाः भिन्नभिन्नाः सन्ति तर्हि भिन्नभिन्नेषु सर्वेषु अपि आदेशेषु कश्चन धर्मः बोधकत्वं तावत् कल्पनीयं विद्यते मम पक्षे तावत् आदेशाः भिन्नभिन्नाः भवन्तु नाम स्थानी एकः एव किल
स्थानिनिष्ठलत्वं धर्मम् आश्रित्य तादृशलत्वावच्छिन्नाः सर्वेपि आदेशाः इति कारणात् तादृशसुत्वावच्छिन्नाः सर्वेपि आदेशाः इति कारणात् बोधकत्वे श्रमः न भवति परस्परव्यभिचरितत्वात् लः कर्मणि इत्याद्यनुशासन आनुगुण्याच्च अन्यच्च वदति सः पश्यतु तत्र त्वदुक्तरीत्या किं वक्तव्यं प्रयोगे ये ति इत्यादयः श्रूयन्ते तेषामेव शक्तिः कल्पनीया तव पक्षे मम पक्षे अहं किं वदन्ति इत्यादिषु शक्तिः मास्तु तस्य ये स्थानिनः सन्ति तेषां शक्तिः तत्र सूत्रप्रमाणमपि अस्ति किं सूत्रं लः कर्मणितभावे च सः किं वदति तत् सूत्रं किं वदति तत्र कर्मणि अर्थे लकाराः कर्मणि अर्थे लकाराः कर्मणि अर्थे तावत् कर्तरि अर्थे अपि लकाराः तर्हि लकाराणामेव कर्तृरूपः अर्थः लकाराणामेव कर्मरूपः अर्थः लकाराणामेव भावरूपः अर्थः तत्र स्पष्टम् उक्तः त्वया किं वक्तव्यं तस्य अन्यथा अर्थवर्णनं कर्तव्यं लः इत्युक्ते लकारस्य स्थाने ये आदेशाः इति अन्यथा अर्थवर्णनं कर्तव्यं तत् कथम् अतः सूत्रमपि प्रमाणं विद्यते लः कर्मणि इत्याद्यनुशासनानुगुण्याच्च न हि आदेशेषु अर्थवत्ताबोधकम् अनुशासनम् उपलभामहे इत्याहुः व्याकरणः अन्यत् किं पश्यतु सर्वं व्याकरणं पश्य सर्वत्र किं विद्यते तत्र ये स्थानिनः सन्ति स्थानिनाम् एव अर्थाः कण्ठरवेण उक्ताः सूत्रेषु कण्ठरवेण साक्षात् तत्र लट् वर्तमाने तिपि इति न उक्तं वर्तमाने लट् इत्येवम् उक्तः एवञ्च आदेशेषु अर्थवत्ताबोधकम् अनुशासनं न हि उपलभामहे तादृशसूत्रं तावत् न प्राप्नुमः इत्याहुः एवञ्च तत्र इदानीं कः प्रयोगे यत् पदं श्रूयते तेषु पदेषु ये वर्णाः सन्ति तेषां वर्णानाम् अत्र वर्णपदेन सत्यं प्रकृतिः प्रत्ययः इति एतत् उभयं ग्राह्यं गकारः औकारः विसर्गः इति तथा मास्तु इदानीं प्रकृति सर्वत्र तावत् प्रत्ययविषये एव विचारः कृतः एवञ्च वर्णः इत्युक्ते विसर्गरूपप्रत्ययः तस्य वाचकत्वं वा तस्यैव वाचकत्वम् इति इतरे शास्त्रकाराः वदन्ति न तस्य वाचकत्वम् इति वैयाकरणाः वदन्ति एतैः ये स्मृताः विधिकोटिः अन्येषां नेति वैयाकरणम् अवगतं वा ते हि बोधकाः इति अन्ये नयति वैयाकरणानां वैयाकरणाः किं वदति तत् स्मृताः एव इति वदन्ति इत्याहुः तान् स्वसाधकयुक्तिभिः निराचष्टे व्यवस्थितेः व्यवहृतेः तद्धेतुन्यायतस्तथा किञ्चाख्यातेन शत्राद्यैः इति अनन्तरं वदति अवगतं साधु वा श्रीगुरुभ्यो नमः